ओम श्री परमात्मने नमः। गीताभ्यास 12-12 श्रेयो हि ज्ञानम अभ्यास। श्रेयो हि ज्ञानम अभ्यास ज्ञानाध्यानम विशिष्यते। पदच्छेद श्रेयः हि ज्ञानम अभ्यास ज्ञानाध्यानम विशिष्यते। ध्यानात् कर्मफलत्यागस्त्यागाच्छान्तिरनन्तरम्। पदच्छेद ध्यानात् कर्मफलत्यागः त्यागात् शांतिः अनन्तरम्। नोट इन द सेकेंड लाइन देर इज नो ब्रेक। ध्यानात् कर्मफलत्यागस्त्यागात् शांतिरनन्तरम्। पदच्छेदाः मेक द रीडिंग इज हियर। ध्यानात् कर्मफलत्यागः त्यागात् शांतिः अनन्तरम्। वाक्यांशः विश्लेषणम्। आई हैव द कॉलम्स हियर। अनुक्रमांकः कर्तृपदीयः कर्मपदीयः अन्ये सुबन्तः विधेयः अव्ययान् कृदन्तः तिङन्तः। ज्ञानम् अभ्यासात् श्रेयः हि। ध्यानं ज्ञानात् विशिष्यते। कर्मफलत्यागः ध्यानात् विशिष्यते। शान्तिः त्यागात् अनन्तरं भवति। अन्वेषः शब्दाभ्यासः। अभ्यासात् ज्ञानं श्रेयः हि। अभ्यासात् अभ्यास स्टडी रेपिटेटिव एक्सरसाइज पुल्लिंगम पंचमी एकवचनम्। ज्ञानम ज्ञान नॉलेज नपुसकलिंगम प्रथमा एकवचनम्। श्रेयः श्रेयस् सुपीरियर विशेषणम् अत्र नपुसकलिंगम प्रथमा एकवचनम्। हि श्योरली अव्ययम्। ज्ञानात् ध्यानं विशिष्यते। ज्ञानात् ज्ञान नॉलेज नपुसकलिंगम पंचमी एकवचनम्। ध्यानं ध्यान मेडिटेशन नपुसकलिंगम प्रथमा एकवचनम्। विशिष्यते विशिष धातोः कर्मणि लटि प्रथमपुरुषः एकवचनम्। विशिष सप्तमगणीयः परस्मैपदी टू पर्टिकुलराइज इंडिविजुअलाइज एटसेट्रा बट दिस इज कर्मणि सो लेट मी गो टू दी मीनिंग इन पैसिव वॉइस। पैसिव वॉइस द मीनिंग इज टू बी बेटर और हायर देन सरपास एक्सेल बी प्रेफरेबल ऑफन विथ एबिलिटी। So here also it is with ablative. This is interesting. Mauna satyam visheshyate. Wow. Dhyanat karma pratyagha visheshyate. Dhyanat. Dhyana. Meditation. Napusakalingam. Panchami. Ekvachanam. Karma pratyagha. Karma pratyagha. Pullingam prathama ekvachanam. कर्मणां फलानां त्यागः कर्मफलत्यागः। रिनन्सिएशन ऑफ द रिजल्ट्स ऑफ वर्क्स और एक्शंस कर्म। अनंतरं त्यागात् शांतिः भवति। अनंतरं अव्ययम्। न अंतरं अनंतरं नैतत् पुरुषः अथवा अंतरेण विना इति अनंतरं अंतरे विना सपत्येव इमीडिएटली सून। त्यागात् त्याग रिनन्सिएशन पुल्लिंगम पंचमी एकवचनम्। शांति पीस स्त्रीलिंगम प्रथमा एकवचनम्। भवति भूधातोः लटि प्रथम पुरुषः एकवचनम्। भू सत्तायाम टू एग्जिस्ट टू बिकम टू बी टू हैपन भ्वादि प्रथमगणीयः परस्मैपदी अकर्मकः सेट। अन्वयार्थः ओवरऑल मीनिंग अभ्यासात् ज्ञानं श्रेयः हि। नॉलेज इज श्योरली सुपीरियर टू प्रैक्टिस। ज्ञानात् ध्यानं विशिष्यते। मेडिटेशन सरपासेस नॉलेज। ध्यानात् कर्मफलत्यागः विशिष्यते। द रिनन्सिएशन ऑफ द रिजल्ट्स ऑफ वर्क्स और एक्शंस एक्सेल्स मेडिटेशन। अनंतरं त्यागात् शांतिः भवति। फ्रॉम रिनन्सिएशन पीस फॉलोज इमीडिएटली। छंदो विश्लेषण श्रेयो हि ज्ञानम अभ्यासात्। श्रेयो हि ज्ञान सो नमभ्या अष्टाक्षराणि नमभ्या एतेषां मात्राः एका द्वे द्वे। ज्ञानाध्यानं विशिष्यते अष्टाक्षराणि सो ज्ञानाध्यानं विशिष्य विशिष्य एतेषां मात्राः एका द्वे एका। ध्यानात् कर्मफलत्यागः त्यागस् अष्टाक्षराणि ध्यानात् कर्म फलत्या फलत्या एतेषां मात्राः एका द्वे द्वे। त्यागात् शान्तिरनन्तरम् अष्टाक्षराणि त्यागात् शांति रनन्त रनन्त एतेषां मात्राः एका द्वे एका।
अस्मिन् द्वादशाध्याये द्वादशे श्लोके अनुष्टुप् छन्दः स्वाध्यायः नोट्स् आफ् सेल्फ् स्टडी. इन् दिस् श्लोकः देर् आर् द वर्ड्स् अभ्यासः एण्ड् कर्मयोगः विच् वेर् आल्सो देर् इन् 12-9 and 12-11. सी अथ चित्तं समाधातुं न शक्नोषि मैश्चरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय. अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव. मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि. अथ एतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं कर्मफलत्यागं ततः कुर्यतात्मवान्. इन् 12-9, 10 and 11 देर् आर् आप्शन्स्. इफ् नाट् स्थिरं चित्तं देन् अभ्यासयोगः. इफ् नाट् अभ्यासः देन् मत्कर्मपरमः. इफ् नाट् मत्कर्मपरमः देन् सर्वकर्मफलत्यागः. रिलेटिव्लि हियर् देर् इस् ग्रेजुएशन् फ्रोम् अभ्यासात् ज्ञानं, ज्ञानात् ध्यानं, ध्यानात् कर्मफलत्यागः. बट् कम्पेरेटिव् स्टडी देर् इस् ग्रेजुएशन् ईवन् इन् 12-9, 10 and 11 एण्ड् देट् ग्रेजुएशन् ईस् इन् दि आर्डर् सर्वकर्मफलत्यागः, मत्कर्मपरमः, अभ्यासः, स्थिरं चित्तम्. इट् सीम्स् दि अभ्यासः इन् 12-9, 12-11 and 10 and 11 ईस् डिफरेण्ट् फ्रोम् अभ्यासः हियर् इन् 12-12. अफ्कोर्स् द वर्ड् अभ्यासः हेस् टु मीनिङ्ग्स्, स्टडी, रेपिटेटिव् एक्ससैजस्. इन् 12-9, 10 and 11 इट् इस् अभ्यासयोगः, स्टडी, नाट् द मण्डेन् रिपिटेटिव् एक्ससैजस्. एक्ससैज् अभ्यासः. द फ्रेज् अभ्यासात् ज्ञानं सीम्स् टु हैपोथिकेट् एट् अभ्यासः हियर् इन् 12-12 इस् ज्ञानविरितः और् मण्डेन् मेकानिकल् रिपिटेटिव् एक्ससैज्. इन् 12-9, 10 and 11 द ग्रेजुएशन् स्टार्ट्स् विच् सर्वकर्मफलत्यागः एण्ड् कल्मिनेट्स् इन् स्थिरं चित्तम्. इन् 12-12 द ग्रेजुएशन् स्टार्ट्स् फ्राम् अभ्यासः एण्ड् कल्मिनेट्स् इन् सर्वकर्मफलत्यागः विच् इस् फालोड् बै शान्तिः. एस् सच् स्थिरं चित्तम् एण्ड् शान्तिः आर् वन् एण्ड् द सेम्. केन् वि ट्राय् फिटिङ्ग् इन् द ग्रेजुएशन् इन् 12-9, 12-10 and 12-11 इन् बिट्वीन् द ग्रेजुएशन् इन् 12 and 12? So, can the overall graduation be Jnanavirita Abhyasaha Jnanam Dhyanam as in 12-12? Karma Phalatyagaha, common to both. Then, Mat Karma Paramaha Abhyasaha as in 12-9, 10, 11. Rather, Abhyasa Yoga. By that, Sthiram Chittam, that is Shanti. Looks logical, practical, doable also. Shubhamastu.